ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः। संजय उवाच तं तथा कृपयाविष्टो मत्स्वपूर्णाकुलेक्षणं विसीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वाकस्मलमिदं विषमे समुपस्थितम् अनादिजुष्टमस्वर्गोमकीर्तिकरमर्जुनो क्लैब्यमास्मगमः पार्थो न इतत्युपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परन्तपो। अर्जुनवाचो कथं भीष्महं संख्ये द्रोणञ्च मधुसूदना इषुभिः प्रतियोत्स्यामि पूजार्हा वरिसूदना। गुरून् हत्वा हि महानुभावान् श्रेयो भोक्तुं भैक्ष्यमपि यः लोके हत्वार्थकामास्तु गुरूनेहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान् न चैतद्विदमा कतरन्नो गरीयो यद्वा जयेमो यदि वा नो जयेयुः। यानेव हत्वा न जिजीविषामस्तेव स्थिता प्रमुखे धार्तराष्ट्राः। कार्पण्यदोषोपहतः स्वभावा पृच्छामि त्वां धर्मसमूढचेताः। यच्छ्रेयः स्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं साधिमां त्वां प्रपन्नं न हि प्रपश्यामि ममानुपद्यात् यच्छोकमुच्छोषणमिन्द्रियाणाम् अवाप्य भूमावसपत्नमृद्धं राज्यं सुराणामपि चाधिपत्यं। संजय उवाचो एवमुक्त्वा हृषीकेशं गुडाकेशः परन्तपः न योत्स्येति गोविन्दो मुक्त्वा तूष्णीं बभूवः। तमुवाच हृषीकेशः प्रहसन्निव भारतो सेनयोरुभयो मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाचो अशोच्यानन्यशोचस्त्वं प्रज्ञावानश्च भाषसे गतासूंश्च नानुशोचन्ति पंडिताः। न त्वेवाहं जातु नासं न तुम नेमे जनाधिपः न चैव न भविष्यामः सर्वे वयमतः परम्। देहिनोऽस्मिन् यथा देहे कौमारं यौवनं जरा तथा देहान्तरप्राप्तिर्धीरस्तत्र न मुह्यति। मात्रस्पर्शास्तु कौन्तेयो शीतोष्णसुखदुःखदा आगमापायिनो नित्यास्तास्तितिक्षस्व भारतो। यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभो समदुःखसुखं धीरं यो मृतत्वाय कल्प्यते। नासतो विद्यते भावो नाभावो विद्यते सतः उभयोरपि दृष्टोऽन्तस्त्वनयोस्तत्त्वदर्शिभिः। अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशमव्ययस्यास्य न कश्चित् कर्तुमर्हति। अन्तवन्ते मे देहा नित्यस्योक्ता शरीरिणः अनाशिनोऽग्रमेयस्य तस्मादिध्यस्य भारतो। ययेनं वेत्ति हन्तारं यश्चैनं हन्मन्यते हतम् उभौ तौ न विजानीतौ नायं हन्ति न हन्यते। न जायते म्रियते वा कदाचिन्नायं भूत्वा भविता वा न भूया अजो नित्यः शाश्वतोऽयं पुराणो न हन्यते हन्यमाने शरीरे। वेदाविनाशिनं नित्यं ययेनजमव्ययम् कथं सत्पुरुषा पार्थं कं घातयन्ति हन्तिकं। वासांसि जीर्णानि यथा विहायो नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावका न चैनं क्लेदयन्त्यापो न शोषयति मारुतः। अछेद्योऽयं मदाह्योऽयमक्लेद्यो शोष्य एव चो नित्या सर्वगतस्थाणुरचलोऽयं सनातनः। अव्यक्तोऽयम् अचिन्त्योऽयम् अविकार्योऽयम् उच्यते। तस्मादेवं विदित्वैमं नानुशोचन्तुमर्हति। अथ चैनं नित्यजातं
नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्युर्ध्रुवं जन्म मृतस्य च तस्मादपरिहार्ये अर्थेन त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवता देवनाम्। आश्चर्यवत् पश्यति कश्चिदेनमाश्चर्यवत् वदति तथैव चान्या आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येनं वेद न चैव कश्चित्। देहि नित्यवध्योऽयं देहे सर्वस्य भारतो तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि। धर्माद्धियुद्धाश्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिना क्षत्रिया पार्थं लभन्ते युद्धमीदृशम्। अथ चेत्त्वमिमं धर्म्यं संग्रामं न करिष्यसि तथा स्वधर्मकीर्तिं च हित्वा पापमवाप्स्यसि। अकीर्ति चापि भूतानि कथयिष्यन्ति तेभ्यां सम्भावितस्य च कीर्तिर्मरणादतिरिच्यते। भयाद्रणादुपरतं मत्स्यन्ते त्वां महारथः येषाञ्च त्वं बहुमतो भूत्वा यास्यसि लाघवम्। अवाच्य बाधाश्च बहून् वदिष्यति तथा तवाहिता निन्दस्तव निन्दन्तस्तव चामर्थं ततो दुःखतरं नु किम्। हतो वा प्राप्स्यसि स्वर्गं जित्वा वा मोक्ष्यसे महीं तस्मादुत्तिष्ठ कौन्तेयो युद्धाय कृतनिश्चया। समदुःखसमे कृत्वा लाभालाभौ जया जयौ ततो युद्धाय युज्यस्व नैव पापमवाप्स्यसि। एषा ते विहिता सांख्ये बुद्धियोगे त्वमां शृणु। बुद्ध्या युक्तो यया पार्थं कर्मबन्धं प्रहास्यसि। नेहाविक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमप्यस्य धर्मस्य जायते महतो भयात्। व्यवसायात्मका बुद्धि रेके कुरु नन्दन बहुशाखा ह्यनन्ताश्च बुद्धयो व्यवसायिनाम्। यामिमां पुष्पितां वाचं प्रवदन्ति विपश्चिता वेदवादरतः पार्थं नान्यदस्तीति वादिनः। कामात्मानः स्वर्गपरा जन्मकर्मफलप्रदां क्रियाविशेषबहुलां भोगैश्वर्यगतिप्रति प्रसक्तानां तथा बृहद्चेतसां व्यवसायात्मका बुद्धिः समाधौ न विधीयते। त्रैगुण्य विषया वेदा निस्त्रैगुण्यो भवार्जुनो निर्द्वन्द्वो नित्यसत्त्वस्थो निरीयोक्षेम आत्मान्। यावनर्थ उदयाने सर्वथा सम्प्लोदिके तान् सर्वेषु वेदेषु ब्राह्मणस्य विचानतः। कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भूमा ते सङ्गोऽस्त्वकर्मणि। योगस्था कुरु कर्माणि संगम त्यक्त्वा धनंजया। सिद्ध्या सिद्ध्यो समो भूत्वा समत्वं योगोच्यते। दूरेण ह्यवरं कर्म बुद्धियोगात् धनंजया। बुद्धौ शरणमन्विच्छ कृपणा फलहेतवा। बुद्धियुक्तो जहाति वे सुकृतदुष्कृते तस्माद्योगाय युज्यस्य योगः कर्मसु कौशलम्। कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः। जन्मबन्धन विनिर्मुक्ताः पदं गच्छन्त्यनामयम्। यदा ते मोहकलिलं बुद्धिर्व्यतिरिष्यति तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च। श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगमवाप्स्यसि। अर्जुनवाचो स्थितप्रज्ञस्य का भाषा समाधिस्तस्य केशव। स्थितधीः किं प्रभासेत किमासीत् व्रजेत् किं श्रीभगवान्वाचो। प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मन्येवात्मनः तुष्टा
स्थितप्रज्ञस्तदोच्यते दुःखेषु अनुद्विग्नमनः सुखेषु विगतस्परः वीतरागभयक्रोधा स्थितिर्धीर्मुनिरुच्यते यः सर्वत्रानविस्नेहस्तत्प्राप्य शुभाशुभं नाभिनन्दन्ति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिताः यदा संहर्ते चायं कुर्वोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिताः विषयाविनिवर्तन्ते निराहारस्य देहिना रसवर्जं रसोप्यस्य परं दृष्ट्वा निवर्तते यततो यापि कौन्तेय पुरुषस्य विपश्चिता इन्द्रियाणि प्रमाथीनि हरन्ति वृषभं मनः तानि सर्वाणि संयम्य युक्ता आसीद मत्परा वसे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संगस्तेषुपजायते संगात् संजायते कामः कामात् क्रोधो विजायते क्रोधात् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमा स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषवियुक्तेषु विषयानिन्द्रियैश्चरन् आत्मवश्यैवधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो यासु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य चायुक्तस्य न चायुक्तस्य भावना न चाभावयता शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणामिचरतां यन्मनोनुविधीयते तदस्य हरित प्रज्ञां वायुर्ना बिम्बहमसि तस्माद्यस्य महाबाहो निगृहीतानि सर्वशा इन्द्रियाणीन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता या नशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागर्ति भूतानि सा नशा पश्यतो मुने आपूर्यमाणवचलप्रतिष्ठं समुद्रमापा प्रविशन्ति तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान्यः सर्वान् पुमाश्चरति निःस्पृहः निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थितिः पार्थ नैनां प्राप्य विमुह्यति स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्माणमृच्छति ओम तत्सत् इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे सांख्ययोगो नाम द्वितीयोऽध्यायः श्रीगोपालकृष्णचरणार्पणमस्तु कृष्णाय वासुदेवाय ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। ओम कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः।